पञ्चश्लोकाः पठिताः खलु अस्माभिः, अथवा षष्ठश्लोकः जातो वा न जातः खलु? प्रायः षष्ठश्लोकं पठनीयम्। अस्तु, पञ्चमश्लोकः आसीत् गतकक्षायाम्। अत्र्यादि सप्तऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखरविभो तव सुप्रभातम्। तावत्पर्यन्तं जातम्। अग्रे पञ्चाननाब्जभवषण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधाः स्तुवन्ति भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखरविभो तव सुप्रभातम्। अत्रापि शेषाद्रिशेखरविभोः तस्यैव सुप्रभातम् उच्यते। इतः परं विष्णोः एव सुप्रभातम् उच्यते। इदानीं एते सर्वे विबुधाः भवन्तं स्तुवन्ति। के विबुधाः? विबुधाः इत्युक्ते देवाः। विबुधाः स्तुवन्ति इत्युक्ते देवाः स्तुवन्ति, देवाः स्तुतिं कुर्वन्ति। के देवाः, के विबुधाः इति चेत् पञ्चाननाब्जभवषण्मुखवासवाद्याः त्रैविक्रमादिचरितं वासवाद्याः एते विबुधाः। पञ्चाननः इत्युक्ते शिवः। अब्जभवः, तत्र अस्माभिः एकैकं पदम् एवं स्वीकरणीयं। पञ्चाननः इति एकं पदम्। अत्र वस्तुतः पञ्चाननाब्जभवषण्मुखवासवाद्याः इति एकमेव पदं, समस्तपदम् एकमेव। किन्तु अत्र के सन्ति इत्युक्ते पञ्चाननः, अब्जभवः, षण्मुखः, वासवः इत्येवं चतुर्णाम् अत्र उल्लेखः कृतः। पञ्चाननः इत्युक्ते शिवः, अब्जभवः इति ब्रह्मा, षण्मुखः सुब्रह्मण्यः, वासवः इन्द्रः देवेन्द्रः। इत्येवं क्रमेण तत्र पञ्चाननः इति शिवस्य कथं नाम इत्युक्ते तत्र एतत्तु प्रसिद्धमस्ति, पुराणे प्रसिद्धमस्ति। शिवस्य पञ्चमुखानि सन्ति इति। तत्पुरुष सद्योजात अघोरा इत्येवं तत्र आहत्य पञ्च। अहं सर्वाणि अपि न स्मरामि। कोऽपि अथवा कापि स्मरति चेत् वदन्तु। एवं पञ्च आहत्य पञ्चमुखानि सन्ति इति। एतानि तत्र सत्यम्, अन्यत् अन्ययोः द्वयोः मुखयोः नाम स्मर्तुं शक्यते वा इति चिन्तयन्नस्मि। अस्तु, अहम् इदानीं न स्मरामि। आहत्य पञ्च आननानि इत्युक्ते पञ्चमुखानि शिवस्य सन्ति इति कारणेन सः पञ्चाननः इति। पञ्च आननानि यस्य सः पञ्चाननः इति शिवस्य। अब्जभवः, अब्जम् इत्युक्ते कमलम्, तस् अब्जे भवति इति अब्जभवः, अथवा अब्जे भवः अब्जभवः। तत्र सप्तमी तत्पुरुषः अपि वक्तुं शक्यते। अब्जे भवः अब्जभवः इति। अब्जे भवति इति विग्रहवाक्यं वयं वदामः चेत् तत्र अब्जभूः इति भवेत्। अतः अब्जे भवः अब्जभवः इति सम्यक् अस्ति। ब्रह्मा इत्यर्थः, इत्युक्ते सः कमले भवति, कमले उपविशति अथवा कमले उत्पन्नः इति कारणेन अब्जभवः। अग्रे षण्मुखः इत्युक्ते सुब्रह्मण्यः, षट् मुखानि यस्य सः षण्मुखः। अग्रे वासवः, वासवः इति इन्द्रस्य पर्यायवाचकः शब्दः। एवञ्च पञ्चाननः, अब्जभवः, षण्मुखः, वासुदेवः इत्याद्याः। इत्याद्याः विबुधाः
विबुधाः इत्युक्ते देवाः। त्रैविक्रमादिचरितं, त्रैविक्रमादिचरितम् इत्युक्ते विष्णोः विविधेषु अवतारेषु तेन यद्यद् कृतं तत्सर्वमपि त्रैविक्रमं चरितम् इत्युक्ते तस्य त्रिविक्रमस्वरूपं चरितं। तत्र त्रैविक्रमादिचरितम् इत्यस्य उभयतः अर्थः भवितुमर्हति। एकं तु वामनावतारे यदा सः स्वशरीरं वर्धितवान्, स्वशरीरं वर्धयित्वा सः त्रिविक्रमः सञ्जातः, तत् चरितम् इत्यपि अर्थः भवति। अपि च त्रैविक्रमं चरितम् इत्युक्ते अत्यन्तं किम् अत्यन्तं व्यापकम्, अत्यन्तं महद्भूतं चरितम् इत्यपि अर्थः भवितुमर्हति। त्रिविक्रमस्य इदं त्रैविक्रमम् इति। त्रैविक्रमं चरितम् इत्युक्ते वामनावतारे त्रिविक्रमः भूत्वा सः यत् कृतवान्, अथवा वामनस्य त्रिविक्रमरूपेण तत्र परिणामः एवं वर्धनम् इति तत् चरितम्, अथवा तस्य अत्यन्तं व्यापकं विस्तृतं सर्वव्यापी यत् चरितमस्ति तत् चरितम् इति उभयथापि वयमर्थं तत्र द्रष्टुं शक्नुमः। तादृशं चरितं स्तुवन्ति इत्युक्ते तादृशं चरितम् उक्त्वा स्तुतिं कुर्वन्ति। के विबुधाः इत्युक्ते देवाः। भाषापतिः पठति वासरशुद्धिमारात्। भाषापतिः, भाषापतिः इत्युक्ते बृहस्पतिः। बृहस्पतिः, वाचस्पतिः, गीष्पतिः इत्येवं तस्य विविधानि नामानि अत्र भाषापतिः इति प्रयुक्तम्। अतः भाषापतिः इत्युक्ते बृहस्पतिः। सः किं करोति? आरात् वासरशुद्धिं पठति। वासरशुद्धिः इत्युक्ते दिनशुद्धिः, पञ्चाङ्गं पठति इति। आरात्, आरादित्यस्य तत्र आरात् इति एतदेकम् अव्ययमस्ति। एतस्य अव्ययस्य वैशिष्ट्यं किम् इत्युक्ते एतस्य अव्ययस्य अर्थद्वयमस्ति। समीपम् इति एकः अर्थः, दूरम् इति अपरः अर्थः। एतदेकं विचित्रं। सामान्यतः शब्दानाम् अनेके अर्थाः भवन्ति एव संस्कृते। अन्यासु भाषासु एकैकस्य शब्दस्य नानार्थकत्वं यथा भवति तदपेक्षया इतोप्यधिकमेव संस्कृते एकस्य शब्दस्य नाना अर्थाः भवन्ति। दशाधिकाः अर्थाः भवन्ति एकस्य शब्दस्य कदाचित्। किन्तु कदाचित् परस्परविरुद्धार्थोऽपि भवति, तदेव वैशिष्ट्यम्। इदानीम् अत्र आरात् इति शब्दस्य समीपम् इत्यपि अर्थः अस्ति, दूरम् इत्यपि अर्थः अस्ति। अतः सः आरात् तिष्ठति इत्युक्ते सः समीपे तिष्ठति इति वा? तत्र आरात् इति पञ्चम्यन्तं पदं नास्ति। एतत् आरात् इति शब्दं पश्यामः चेत् एतत् पञ्चम्यन्तम् इति भाति, किन्तु वस्तुतः पञ्चम्यन्तः शब्दः नास्ति, अपि तु एतद् अव्ययमस्ति। एवञ्च एतस्य शब्दस्य समीपे इत्यपि, सः आरात् तिष्ठति इत्युक्ते सः समीपे तिष्ठति इत्यपि अर्थः भवति, सः दूरे तिष्ठति इत्यपि अर्थः भवितुमर्हति। अतः अत्र इदानीं बृहस्पतिः आरात् वासरशुद्धिं पठति इत्युक्ते समीपे स्थित्वा इति अर्थं वयं स्वीकर्तुं शक्नुमः। भवतु नाम तादृशाय हे शेषाद्रिशेखर विभो एतत् पूर्वमपि आगतं तव सुप्रभातम् इति अत्र सुप्रभातम् उच्यते। अनन्तरम् ईषत् प्रफुल्लसरसीरुहनारिकेलपूगद्रुमादिसुमनोहरपालिकानाम् आवातिमन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम्।
ईषत् प्रफुल्ल सरसीरुह नारिकेल पूगद्रुमादि सुमनोहर पालिकानाम् अनिलः दिव्यगन्धैः सह मनोहर पालिकानां दिव्यगन्धैः सह अनिलः मन्दम् आवाति। तत्र ईषत् प्रफुल्ल सरसीरुह नारिकेल पूगद्रुमादि सुमनोहर पालिकानां दिव्यगन्धैः सह मन्दम् अनिलः आवाति। अत्र एतत् पूर्वार्धम् एकमेव पदमस्ति। ईषत् प्रफुल्ल सरसीरुह नारिकेल पूगद्रुमादि सुमनोहर पालिकानाम्। ईषत् प्रफुल्ल सरसीरुहम्, ईषत् प्रफुल्लम्, ईषत् प्रफुल्लम् इत्युक्ते किञ्चित् विकसितम्। इदानीं प्रातःकालः खलु, इदमिदानीं सूर्योदयः जातः, अतः कमलस्य विकसनम् इदानीं प्रचलति। इतोपि कमलानि सम्पूर्णतया न विकसितानि, कमलानि विकसन्ति सन्ति। अतः ईषत् प्रफुल्लं यत् सरसीरुहं यत् कमलं तदेकम्। नारिकेलं कोकोनट्। पूगद्रुमः, पूगद्रुमः इत्युक्ते पूगस्य वृक्षः। पूगः इति जानन्ति खलु, तत्र अरकनट् इति वदन्ति आङ्ग्लभाषायां। सुपारि, अडिके मर कन्नडभाषायां, तदेव पूगः इति, पूगद्रुमः। एतेषां पूगद्रुमादि सुमनोहर पालिकानाम्, एतेषां सुमनोहर पालिका इत्युक्ते एतेषां सुमनोहरम् उद्यानम् इत्युक्ते यत्र एतेषां वर्धनं भवति, तेषाम् इत्युक्ते तस्मात् उद्यानात् यः वायुः वाति सः वायुः एतेषां दिव्यगन्धैः, इत्युक्ते सरसीरुहस्य, नारिकेलस्य, पूगद्रुमस्य एतेषां सर्वेषां दिव्यगन्धैः अथवा एतेषां यदुद्यानमस्ति तस्य उद्यानस्य दिव्यगन्धैः सह अनिलः मन्दम् आवाति। अनिलः इत्युक्ते वायुः, मन्दं शनैः शनैः आवाति। आवाति इत्यस्य वस्तुतः अर्थद्वयं भवति। तत्र तु अस्माभिः तु इदानीम् आवाति इत्यत्र आङ् इति उपसर्गः अस्ति। यदा तस्य उपसर्गस्य प्रयोगः क्रियते तदानीं किञ्चित् इति एकः अर्थः, पुनः आसमन्तादिति द्वितीयः अर्थः। अत्र तु किञ्चित् इति अर्थः तथा न युज्यते, अतः आसमन्तात् इत्युक्ते सर्वत्र, तस्मिन् परिसरे सर्वत्रापि इति अर्थः स्वीकरणीयः भवति। इत्युक्ते आसमन्तात् वाति। वाति इत्युक्ते वायुः वाति, वाति इति क्रियापदं, तत्र विण्ड् ब्लोस् इति वदन्ति खलु। तत्र किं वाति इति एतत् द्वितीयगणे विद्यमानं क्रियापदं, वाति वातः वान्ति इति। वायुः वाति, यथा नदी प्रवहति तथा वायुः वाति। एवञ्च आवाति इति आङ् इति उपसर्गोऽपि अत्र योजितः, इत्युक्ते आसमन्तात् इत्युक्ते सर्वत्रापि वाति, सर्वत्रापि वायुः प्रवहति, वायुः सञ्चरति। एवञ्च तेषां वृक्षाणां दिव्यगन्धैः सह एषा वायुः सर्वत्रापि सञ्चरन् अस्ति। अतः हे शेषाद्रिशेखर विभो तव सुप्रभातम् इति। अनन्तरम् उन्मील्य नेत्रयुगमुत्तमपञ्जरस्थाः पत्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमथकेलिशुकाः पठन्ति
शेषाद्रिशेखर विभो तव सुप्रभातम्। किमासीत्? उन्मील्य नेत्रयुगम् उत्तमपञ्जरस्थाः। उत्तमपञ्जरस्थाः, उत्तमपञ्जरे स्थिताः, उत्तमपञ्जरे विद्यमानाः के शुकाः। अग्रे शुकाः इति उक्तमस्ति, तेन सह अन्वयः। उत्तमपञ्जरे विद्यमानाः शुकाः किं कुर्वन्ति? नेत्रयुगम् उन्मील्य, नेत्रयुगम् इत्युक्ते नेत्रद्वयम्, नेत्रद्वयम् उन्मील्य उद्घाट्य पात्रावशिष्टकदलीफलपायसानि, तत्र पात्रे इत्युक्ते नैवेद्यरूपेण समर्पितं यत् इति वा, तत्र विद्यमाने पात्रे अवशिष्टं यत् कदलीफलं तथैव तत्र अवशिष्टं यत् पायसम्, एतत् सर्वमपि पात्रावशिष्टकदलीफलपायसानि, पात्रे अवशिष्टानि कदलीफलानि तथैव पात्रे अवशिष्टानि पायसानि च भुक्त्वा खादित्वा ते केलिशुकाः। कीदृशाः शुकाः? केलिशुकाः। केलिशुकाः इत्युक्ते क्रीडाशुकाः, लीलाशुकाः इत्युक्ते क्रीडार्थं तत्र पालिताः शुकाः इत्यर्थः। इत्युक्ते पूर्वं पञ्जरे ये शुकाः पाल्यन्ते स्म, पञ्जरे संस्थाप्य ये शुकाः पाल्यन्ते स्म, ते क्रीडाशुकाः इति उच्यन्ते। इत्युक्ते क्रीडार्थं तेषां पालनस्य उद्देश्यं किं? क्रीडार्थं। तेन शुकेन सह क्रीडन्ति तत्र जनाः। अतः तत्र पञ्जरेषु विद्यमानाः क्रीडाशुकाः केलिशुकाः, केलिः इति शब्दस्य क्रीडा इत्यर्थः। एवञ्च ते केलिशुकाः सलीलं पठन्ति। सलीलम् इत्युक्ते अनायासेन, पठन्ति इत्युक्ते वदन्ति। किं वदन्ति? तेभ्यः यद् अभ्यस्तं तद् वदन्ति। इत्युक्ते तत्र कदाचित् स्तोत्रमपि स्यात्। अत्र तु अस्मिन् प्रसङ्गे तु स्तोत्रमेव भवितुमर्हति। तादृशं स्तोत्रं ते शुकाः पठन्ति। अतः हे शेषाद्रिशेखर विभो तव सुप्रभातम्। अनन्तरं तन्त्री प्रकर्ष मधुरस्वनया विपञ्च्या गायत्यनन्तचरितं तव नारदोऽपि भाषा समग्रमसकृत्करचा असकृत्करचाररम्यं शेषाद्रिशेखर विभो तव सुप्रभातम्। तन्त्री प्रकर्ष मधुरस्वनया विपञ्च्या गायति अनन्तचरितं तव नारदोऽपि। नारदः देवर्षिः, सः तु तस्य गीतेन प्रसिद्धः, सः तु गायकः। सः तु सङ्गीतस्य कश्चन किं प्रवर्तकः इत्यपि वक्तुं शक्यते। तत्र नारदस्य वीणा विपञ्ची इति वीणापि प्रसिद्धा। किन्तु तस्य नारदस्य प्रायः महती, नारदस्य वीणायाः नाम महती इति मया श्रुतमासीत्। सरस्वत्याः वीणायाः नाम विपञ्ची इति। अस्तु, तत् एकवारं पुनः पश्यामि। आहत्य विपञ्ची इत्यत्र वीणायाः नाम। तां वीणां वादयन् किं गायति नारदः? तन्त्री प्रकर्ष मधुरस्वनया विपञ्च्या गायति अनन्तचरितं तव, तव अनन्तचरितं गायति।
तव अनन्तं यत् चरितम् अपरिमितं यत् चरितं तव तत् चरितं सः गायति। कीदृश्या विपञ्च्या तन्त्री प्रकर्ष मधुरस्वनया तन्त्र्याः प्रकर्षेण प्रकर्षणम् इत्युक्ते आकर्षणम् इत्युक्ते तन्त्र्याः स्पन्दनं यत् क्रियते तदेव तन्त्री प्रकर्षणम्। एवञ्च तन्त्री प्रकर्षणेन यत् मधुरस्वनम् उत्पद्यते यः मधुरस्वनः उत्पद्यते स्वनः इति तत्र पुंलिङ्गे भवति। तन्त्र्याः प्रकर्षेण यः मधुरः स्वनः उत्पद्यते तादृशेन स्वनेन युक्ता भवति विपञ्ची इत्युक्ते सा वीणा। अतः अत्र तन्त्री प्रकर्ष मधुरस्वनया इति अत्र बहुव्रीहि समासः। अतः एव स्त्रीलिङ्गे यद्यपि स्वनः इति शब्दः पुंलिङ्गे अस्ति अत्र तु बहुव्रीहि समासः अस्ति इति कारणेन विपञ्च्याः विशेषणमस्ति इति कारणेन स्त्रीलिङ्गे अस्ति एतत् पदम्। तन्त्र्याः प्रकर्षः तन्त्री प्रकर्षः तन्त्री प्रकर्षेण मधुरः तन्त्री प्रकर्ष मधुरः। आदौ षष्ठी तत्पुरुषः तन्त्र्याः प्रकर्षः तन्त्री प्रकर्षः इत्यत्र षष्ठी तत्पुरुष समासः। तन्त्री प्रकर्षेण मधुरः तन्त्री प्रकर्ष मधुरः इत्यत्र तृतीया तत्पुरुषः समासः। तन्त्री प्रकर्ष मधुरः स्वनः यस्याः सा तन्त्री प्रकर्ष मधुरस्वना इति स्त्रीलिङ्गशब्दः। तया तन्त्री प्रकर्ष मधुरस्वनया तादृश्या विपञ्च्या तादृश्या वीणया नारदः अपि तव अनन्तचरितं गायति। तव असीमम् अनन्तम् अपरिमितं यत् चरितमस्ति तत् सः गायति। भाषा समग्रम् असकृत् करचाररम्यम् तत् चरितं कीदृशम्? भाषा समग्रम् भाषा समग्रम् इत्युक्ते भाषया समग्रम् इति। भाषया समग्रम् इत्युक्ते किम्? भाषया परिपूर्णम् इत्युक्ते भाषया परिपुष्टम्। तत्र नारदः गायति खलु, नारदः तु विद्वान् एव, अतः तस्य सः यद् गायति यां भाषां सः प्रयुङ्क्ते सा तु इत्युक्ते तेन यद् गीयते तत् भाषा समग्रमस्ति इत्युक्ते भाषया परिपुष्टमस्ति भाषया परिपूर्णमस्ति। असकृत् करचारुरम्यम् असकृत् करचाररम्यम् असकृत् इत्युक्ते अनेकवारम् इत्यर्थः। सकृत् इत्युक्ते एकवारम् असकृत् इत्युक्ते अनेकवारम्। असकृत् करचारेण करस्य चारः करचारः तत्र करस्य चारः इति तस्य चरितम् इत्यस्यापि विशेषणं भवितुम् अर्हति, गायति इत्यस्यापि क्रियाविशेषणमपि भवितुम् अर्हति। इत्युक्ते नारदः कथं गायति इत्युक्ते भाषासमग्रं गायति। अत्र इदानीं भाषासमग्रम् इति पदम् असकृत्करचाररम्यम् इति एतत् पदद्वयमपि गायति इत्यस्यापि विशेषणम् इत्युक्ते क्रियाविशेषणमपि भवितुम् अर्हति। क्रियाविशेषणं चेत् अत्र द्वितीयाविभक्तौ नपुंसकलिङ्गं द्वितीयाविभक्तिः एकवचनं च एव भवति सामान्यतः। एवञ्च भाषासमग्रं गायति इत्यपि अन्वयं कर्तुं शक्नुमः। इत्युक्ते किं? भाषासमग्रं गायति इत्युक्ते भाषया तत् गानं यथा समग्रं स्यात् तथा गायति।
तेन यद् गीतं गीयते तद् गीतं यथा भाषया समग्रं स्यात् तथा तेन गीयते, तथा सः गायति। अतः भाषासमग्रम् इति क्रियाविशेषणत्वेन स्वीकृतं चेत् तथा। असकृत्करचाररम्यम् इत्यपि गायति इत्यस्य विशेषणत्वेन वयं वक्तुं शक्नुमः, स्वीकर्तुं शक्नुमः। इत्युक्ते असकृत् यः करचारः इत्युक्ते पुनः पुनः क्रियमाणः यः हस्तस्य पुनः पुनः क्रियमाणं यत् हस्तस्य चालनं तेन तस्य गानं रम्यम् इति। अथवा तत्र करचारः इत्यस्य तत्र करे तेन यत् ध्रियते तालः सोऽपि भवितुमर्हति। तेन रम्यं यत् गानं तादृशं गानं सः करोति, तथा सः गायति। अतः हे शेषाद्रिशेखर विभो तव सुप्रभातम्। अनन्तरं भृङ्गावली च मकरन्दरसानुविद्धझङ्कारगीतनिनदैः सह सेवनाय निर्यात्युपान्तसरसीकमलोदरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातम्। भृङ्गावली, भृङ्गावली इत्युक्ते भृङ्गानाम् आवली, आवली इत्युक्ते पङ्क्तिः। अत्र भृङ्गाः इत्युक्ते भ्रमराः, भ्रमराणां या आवली अस्ति, या पङ्क्तिः अस्ति कीदृशी आवली सा मकरन्दरसानुविद्धझङ्कारगीतनिनदैः, झङ्कारगीतनिनदैः सह सेवनाय निर्याति। मकरन्दरसानुविद्धझङ्कारगीतनिनदैः, तत्र झङ्कारगीतम् इत्युक्ते भ्रमरैः क्रियमाणः शब्दः इत्युक्ते तत्र गुय् इति शब्दः क्रियते खलु तेन भ्रमरेण, सः शब्दः तदेव झङ्कारगीतम्। अतः झङ्कारगीतस्य यः निनदः, निनदः इत्युक्ते मधुरस्वनः इत्यर्थः, मधुररवः, मधुरस्वरः। तैः निनदैः सह पुनः तत्र झङ्कारगीतं कीदृशं मकरन्दरसानुविद्धझङ्कारगीतनिनदैः। झङ्कारगीतं ते किमर्थं कुर्वन्ति? मकरन्दरसेन ते अनुविद्धाः इत्युक्ते मकरन्दरसेन ते लिप्ताः, अनुविद्धाः इत्युक्ते तत्र लिप्ताः। मकरन्दरसेन अनुविद्धाः लिप्ताः ये भ्रमराः सन्ति ते झङ्कारगीतनिनदैः सह सेवनाय, कस्य सेवनाय? मकरन्दसेवनाय। क्षम्यतां, सेवनाय इत्युक्ते भवतः सेवनाय, भवतः सेवनम् इत्युक्ते भवतः सेवां कर्तुम् इत्यर्थः। सेवनम् इत्युक्ते मकरन्दस्य सेवनं तैः कृतम् एतावता, मकरन्दस्य सेवनं कृत्वा इदानीं कमलोदरात् निर्याति इत्युक्ते निर्गच्छति। कमलानाम् उदरे इदानीं सन्ति इत्युक्ते कमलानाम् अन्तः, कमलानाम् अन्तः तत्र मकरन्दं एतावत्पर्यन्तं सेवितवन्तः भ्रमराः, इदानीं तेन मकरन्देन अनुविद्धाः सन्ति, मकरन्देन लिप्ताः सन्ति। मकरन्देन लिप्ताः सन्तः ते तत्र झङ्कारगीतनिनदं ते कुर्वन्ति। एवञ्च तेन निनदैः सह तस्मात् कमलोदरात् इत्युक्ते कमलस्य मध्यभागात् ते भ्रमराः निर्यान्ति। अत्र निर्याति इति एकवचने अस्ति। किमर्थम् इत्युक्ते तत्र भृङ्गावली इति एकवचने प्रयुक्तम्। इत्युक्ते बहवः भृङ्गाः सन्ति किन्तु भृङ्गावली, भृङ्गानाम् आवली इति तत्र उक्तम्, अतः एकवचने।
एवञ्च भृङ्गावली निर्याति। किमर्थं निर्याति? तव सेवनाय, तव सेवां कर्तुम्। हे शेषाद्रिशेखर विभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धझङ्कारगीतनिनदैः सह सेवनाय निर्यात्युपान्तसरसीरुह सरसीकमलोदरेभ्यः उपान्तसरसीकमलोदरेभ्यः। उपान्तम् इत्युक्ते समीपम् इति। तत्र समीपे विद्यमाना या सरसी, सरसी इत्युक्ते सरोवरः, तस्यां सरस्यां जातानि यानि कमलानि इत्युक्ते तस्यां सरस्यां विद्यमानानि यानि कमलानि, तस्याः सरस्याः यानि कमलानि, तस्य सरोवरस्य यानि कमलानि, तेषां कमलानाम् उदरेभ्यः इत्युक्ते कमलानाम् अन्तः ते उपविश्य मकरन्दं सेवन्ते। अतः तस्मात् कमलोदरात् अथवा तेभ्यः कमलोदरेभ्यः तेषां कमलानां मध्यभागात् ते सा भृङ्गावली निर्याति, निर्गच्छति इति। पुनः अत्र याति इत्यपि द्वितीयगणे विद्यमानं क्रियापदं, यथा वाति इति द्वितीयगणे अस्ति तथैव याति इत्यपि द्वितीयगणे अस्ति। निर्याति इत्युक्ते निर्गच्छति। हे शेषाद्रिशेखर विभो तव सुप्रभातम्। अस्तु। अनन्तरं योषागणेन वरदध्निविमथ्यमाने घोषालयेषु दधिमन्थनतीव्रघोषाः रोषात् कलिं विदधते ककुभश्च कुम्भाः शेषाद्रिशेखर विभो तव सुप्रभातम्। योषागणेन वरदध्निविमथ्यमाने घोषालयेषु दधिमन्थनतीव्रघोषाः रोषात् कलिं विदधते ककुभश्च कुम्भाः शेषाद्रिशेखर विभो तव सुप्रभातम्। योषागणेन, योषागणः इत्युक्ते स्त्रीणां गणः। योषा इत्युक्ते स्त्री इत्यर्थः। योषित्, योषा इति स्त्री इत्यस्मिन् अर्थे एतानि पदानि सन्ति। एवञ्च योषागणेन, योषाणां गणेन, स्त्रीणां गणेन वरदध्नि विमथ्यमाने, वरदधि एते मथ्नन्तः सन्ति। एते इति न, एताः मथ्नत्यः सन्ति। इत्युक्ते तत्र विद्यमानाः योषितः इत्युक्ते तत्र विद्यमानाः महिलाः वरदधि मथ्नन्ति इत्युक्ते दध्नः मन्थनं कुर्वन्ति। वरदधि इत्युक्ते श्रेष्ठं दधि। अत्र तु वरदध्नि विमथ्यमाने इति कर्मणि प्रयोगः। कर्मणि प्रयोगः तस्य कर्मणि सतिसप्तमी प्रयोगः। दधि विमथ्यमानम् अस्ति। अत्र कर्मणि प्रयोगः इत्युक्ते सत्यं, वरदध्नि विमथ्यमाने इति कर्मणि प्रयोगः, सतिसप्तमी प्रयोगः यथा मया उक्तम्। वरदधि विमथ्यमानम् अस्ति, तत्र उभयत्रापि सप्तमी विभक्तिः प्रयोक्तव्या। वरदध्नि विमथ्यमाने, वरदधि इत्यस्य सप्तम्यन्तं रूपं वरदध्नि इति। एवञ्च वरदध्नि विमथ्यमाने सति इत्युक्ते दधिमन्थनं तत्र योषागणेन क्रियमाणम् अस्ति। तस्मिन् सन्दर्भेषु घोषालयेषु दधिमन्थन तीव्रघोषाः, घोषालयः, घोषालयः इत्युक्ते
घोषः इत्यस्य वस्तुतः आभीराणां ग्रामः इत्यर्थः। तत्र विद्यमानाः आलयाः, आलयाः इत्युक्ते गृहाणि, आलयः इति शब्दस्य गृहम् इत्यर्थः। घोषालयः इत्युक्ते आभीराणाम्, आभीराः इत्युक्ते मेषपालाः। तेषां ग्रामः, तेषां ग्रामे दधिमन्थनतीव्रघोषाः श्रूयन्ते, इत्युक्ते दधिमन्थनस्य तीव्रघोषः। दधिमन्थनं के कुर्वन्ति? योषागणः करोति, इत्युक्ते योषितः दधिमन्थनं कुर्वन्ति, स्त्रियः दधिमन्थनं कुर्वन्ति। तस्य दधिमन्थनस्य तीव्रघोषः इदानीं प्रचलति। तस्मिन् सति रोषात् कलिं विदधते ककुभश्च कुम्भाः। रोषात् कलिं विदधते, कलिं कलिं विदधते ककुभः। तत्र कलिः इति अत्र कस्मिन् अर्थे प्रयुक्तम् इति भवतां तत्र पुस्तकेपि, पुस्तके अथवा भवतां समीपे यदस्ति तत्रापि कलिः इत्येव अस्ति खलु? अस्तु अस्तु महोदय। वाणी गारु कलि అంటే బటర్ మిల్క్ అండి? बटर मिल्क न, वस्तुतः कल्यम् इति शब्दः अस्ति। कल्यम् इति शब्दस्य तत्र प्रातःकाले यत् यवागुः निर्मीयते, इत्युक्ते तत्र विशेषरूपेण तत्र केरळराज्ये अपि तत् कुर्वन्ति, तस्य कल्यम् इति पदमस्ति। किन्तु कलिः इति शब्दस्य एषः अर्थः अस्ति वा इति द्रष्टव्यम्। बटर मिल्क इति अर्थं यदि स्वीकुर्मः तर्हि तत्र रोषादिति अस्ति। ककुभश्च कुम्भाः, ककुभः इत्युक्ते दिशः इत्यर्थः, कुम्भाः इत्युक्ते घटाः, कुम्भः इत्युक्ते घटः इत्यर्थः। तत्र मम तु तत्र वाक्यस्य अन्वयः अपि भवेत् खलु, तत् विषयेपि मम अस्तु, तस्य अन्वयः कथम् इति अहं तद् दृष्ट्वा अग्रिमकक्षायां वदिष्यामि। यतोहि ककुभः इति तत्र बहुवचने भवति। ककुब् इति शब्दः तत्र भकारान्तं प्रातिपदिकमस्ति। ककुप्, ककुभौ, ककुभः इति। किन्तु कुम्भाः इत्यस्य ककुभः इति प्रथमान्तं चेत् तत्र कथम् इति अहम् एतद् दृष्ट्वा वदिष्यामि, अन्वयः कथं तत्र भवति इति। शेषाद्रिशेखर विभो तव सुप्रभातम्, अत्रापि तस्य सुप्रभातम् उच्यते। अनन्तरं पद्मेशमित्रशतपत्रगतादिवर्गाः कर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्या भेरी निनादमिव बिभ्रति तीव्रनादं शेषाद्रिशेखर विभो तव सुप्रभातम्। पद्मेशमित्र शतपत्रगतालिवर्गाः, शतपत्रम् इत्युक्ते तत्र कमलम्।
पद्मेशः इत्युक्ते तत्र पद्मेशः इति शब्दस्य वस्तुतः तत्र पद्मं तत्र शब्दद्वयमस्ति, एकं तु पद्मम् इति नपुंसकलिङ्गशब्दः। तदानीं पद्मेशः इत्युक्ते कमलम् इत्यर्थः भवति। इत्युक्ते पद्मेशः इत्युक्ते सूर्यः इत्यपि अर्थः भवितुमर्हति, कमलानाम् ईशः इत्यपि अर्थः भवितुमर्हति। पद्मा इति आकारान्तशब्दः, आकारान्तस्त्रीलिङ्गशब्दः स्वीकृतः चेत् पद्मायाः ईशः पद्मेशः इत्युक्ते विष्णुः इति अर्थः भवति। अस्तु, इतः अग्रिममहं अग्रिमकक्षायाम् अनुवर्तयामि, तत्र किञ्चित् अहं दृष्ट्वा वदिष्यामि। एतावति भागे यदि कोऽपि सन्देहः अस्ति, पूर्वतनश्लोके अहं यदुक्तवान् रोषात् कलिं विदधते ककुभश्च कुम्भाः इति, तस्य वाक्यस्यापि अन्वयम् अहम् अग्रिमकक्षायां वदिष्यामि। तावत्पर्यन्तं यदि कोऽपि सन्देहः अस्ति चेत् पृच्छन्तु। तावत्पर्यन्तम् इत्युक्ते दशमश्लोकपर्यन्तं। तत्र 11 श्लोके दध्नि इति अस्ति खलु, वरदध्नि इति। सत्यं। किमर्थं सप्तमी विभक्ति एकं पदमिव दृश्यते अत्र मम समीपस्थ मुद्रणे, वरदध्नि विमध्यमाने इति। सत्यं। तत्र अधः घोषालयेषु दधिमन्थन इति अस्ति, तत्र तु षष्ठी नास्ति। किमर्थं पूर्वं सप्तमी अस्ति वरदध्नि इति? तत्र सरिसप्तमी प्रयोगः, अतः पृथक्तया वरदध्नि विमध्यमाने इति पदद्वयं भवेत् खलु? पदद्वयमस्ति, तत्र पदद्वयमेव अस्ति। ओ अस्तु। तत्र वस्तुतः मुद्रणे तत् एकपदमिव दृश्यते, किन्तु वस्तुतः पदद्वयमस्ति तत्र। अस्तु, तदेव मम प्रश्नः आसीत्। तत्र वरदध्नि इति एकं पदम्, अनन्तरं विमध्यमाने इति पृथगेव पदं तत् इति। तत्र सति सप्तमी, वरदध्नि विमध्यमाने सति इति। वरदधि विमध्यमानम् अस्ति, तस्मिन् वरदध्नि विमध्यमाने सति इति तत्र प्रयोगः। अपि च तत्र पूर्वं महति इति उक्तवान् खलु, नारदस्य विपञ्चेः नाम। अत्र सरस्वत्याः तु कच्छपि इति अस्ति। कच्छपि इति अस्ति तत्र, सत्यं। महति इति एका वीणा अस्ति, नारदस्य एव। तत्र विपञ्चि इत्युक्ते केवलं वीणा इति अर्थः अस्ति, कस्य वीणायाः नाम नास्ति। तथा पदकोशे दृष्टवती। विपञ्चि इत्युक्ते केवलं वीणा इति अस्ति। इत्युक्ते यथा वल्लकी इति तथा विपञ्चि इत्यस्यापि स्यात्। तदेव नारदस्य वीणा चेत् तस्य विशिष्टं नाम महति इति पदमस्ति खलु तत्र। सरस्वत्याः कच्छपि इति, तदेव सत्यम्। अपि च शिवस्य मुखानि सन्ति खलु। तद् अघोर तत्त्व महोदय, अघोर ईशान एकं तु तत्पुरुष इति, अपरं सद्योजात इति। वामदेव अघोर ईशान। अस्तु अस्तु, इदानीं सर्वाणि स्मृतानि। तत्पुरुष सद्योजात अघोर वामदेव अघोर ईशान। सत्यम्।
अत्र अन्यः प्रश्नः अस्ति यद् आ इति यथा भवान् उक्तवान् खलु आरात् तथा एव आमाम् आ वर्षेभ्यः इति आ इति पृथक्तया एकमेव पदं दृश्यते तस्य अर्थः कः? न तत्र आवर्षात् अथवा आवर्षेभ्यः इत्यादिषु आङ् इति सः उपसर्गः नास्ति। तत्र पश्यतु आरात् इति यत् पदमस्ति तत् सम्पूर्णतया भिन्नमेव। तत्र आङ् इत्यस्य प्रयोगः एव नास्ति। आरात् इति तत्र तदेकम् अव्ययम्। तत्र तु आ इति पृथक् रात् इति पृथक् तथा किमपि नास्ति। तथा समासः न कृतः तत्र। किन्तु आवाति अथवा आगच्छति आनयति इत्यादिषु अपि आङ् इत्यस्ति। तथैव आवर्षात् आवर्षेभ्यः इत्यादिषु अपि आ इति अस्ति। तत्र सर्वत्रापि तत्र आवाति इति क्रियापदे यत् आङ् इत्यस्ति सः उपसर्गः। यतोहि उपसर्गः इति नाम तदा एव भवति यदा क्रियापदेन सह तस्य योगः भवति। अतः आवाति इत्यत्र वाति इति क्रियापदेन सह तस्य योगः अस्ति इति कारणेन तत्र आङ् इति उपसर्गः। किन्तु आवर्षेभ्यः अथवा आवर्षात् इति यत्किमपि भवतु एकवचने वा बहुवचने वा तत्र आङ् इति केवलम् अव्ययम्। किन्तु तत्र आङ् इति पृथगेव। पृथग् इत्युक्ते किं? तत्र आङ् इति शब्देन सह वर्षशब्दस्य समासः विकल्पेन क्रियते। तत्र आ वर्षेभ्यः इति पृथक् पृथगपि वयं वक्तुं शक्नुमः। आ वर्षेभ्यः इति पृथक् पृथगपि वयं वक्तुं शक्नुमः। सामान्यतः आ दशवर्षेभ्यः इत्यादि एतादृशप्रयोगान् कुर्वन्ति। भवतु नाम तत्र आ इत्यस्य पृथक् प्रयोगः अपि कर्तुं शक्यते यतोहि तस्य स्वतन्त्रप्रयोगः अपि अस्ति। एवमेव समासमपि कर्तुं शक्नुमः आदशवर्षेभ्यः इति। किन्तु उभयत्रापि तत्र आङ् इति अव्ययमेव। अर्थः तु समानः एव। अस्तु महोदय, अवगतम्। अर्थः तत्र समासं कुर्मः चेदपि अथवा न कुर्मः चेदपि अर्थः समानः एव। अस्तु, धन्यवादः। अपि च अन्यः तत्र गतवर्गे सुप्रजाः इति विषये पठितवन्तः खलु? आमामां सत्यं सत्यं। समासं वयं सुप्रजाः यस्याः सा इति विग्रहवाक्यं चेत् समस्तपदं कथं भवितुम् अर्हति? सुप्रजाः यस्याः सा। तत्र किं वक्तव्यं? किं वक्तुमिच्छति भवती? यदि एकं विग्रहवाक्यम् अस्ति इति मन्यतु, यथा सुप्रजाः यस्याः सा इत्युक्ते यस्याः सुप्रजाः सन्ति, अपत्यानि सन्ति, तस्मिन् अर्थे विग्रहवाक्यं सुप्रजाः यस्याः सा इति भवति चेत् तर्हि समस्तपदं कथं भवति? तत्र एवमस्ति। इदानीं काचित् महिला अस्ति, तस्याः शोभना प्रजा अस्ति इति भवती वक्तुम् इच्छति खलु? आमां, सत्यं। काचित् महिला अस्ति, तस्याः या प्रजा इत्युक्ते यः पुत्रः, प्रजा इति तत्र पुत्रोऽपि भवितुमर्हति, पुत्री अपि भवितुमर्हति। तत्र वस्तुतः सुप्रजाः इति भवति। सुप्रजाः इति तत्र बहुवचनप्रयोगः नास्ति, एकवचनप्रयोगः एव। तत्र सुप्रजाः इति तत्र सकारान्तशब्दः। शोभना प्रजा यस्याः इति तत्र विग्रहवाक्यम्। एतदेव विग्रहवाक्यं खलु भवती इच्छति? सत्यं। शोभना प्रजा यस्याः सा इत्यस्मिन् अर्थे सुप्रजाः इति एकवचनप्रयोगः। इत्युक्ते सुप्रजस् इति सकारान्तशब्दः तत्र। इत्युक्ते यद्यपि प्रजा इति शब्दः आकारान्तः अस्ति, तर्हि कथम् अत्र सकारान्तं भवति इत्युक्ते
तत्र समासान्तः प्रत्ययः कश्चन योज्यते। नञ् इति अव्ययेन सह, सु इति अव्ययेन सह, दुस् इति अव्ययेन सह। प्रजाशब्दस्य मेधाशब्दस्य च यदा समासः क्रियते तदानीं तत्र समस्तपदं सकारान्तं भवति। अतः पुल्लिङ्गे अपि प्रजाः एव, तदपि सत्यं, पुंलिङ्गेऽपि स्त्रीलिङ्गेऽपि सर्वाणि रूपाणि समानानि, उभयत्रापि सकारान्तः। अविद्यमाना प्रजा यस्याः सा अप्रजाः अथवा सः अप्रजाः, अप्रजस् इति शब्दः। तथैव शोभना प्रजा यस्य सः अथवा यस्याः सा सुप्रजाः। तथैव दुस् इत्यनेन सह विग्रहवाक्यं वक्तव्यं चेत् दुर्गता इति पदं स्वीकरणीयं। दुर्गता प्रजा यस्य सः अथवा यस्याः सा दुष्प्रजाः। एवमेव प्रजाशब्दस्य यथा तथा मेधाशब्देन सह, मेधा इत्यपि वस्तुतः आकारान्त स्त्रीलिङ्गशब्दः। अत्रापि अविद्यमाना मेधा यस्य सः अमेधाः, अमेधस् इति शब्दः। तथैव शोभना मेधा यस्य सः अथवा यस्याः सा सुमेधाः। तथैव दुर्गता मेधा यस्याः सा अथवा यस्य सः दुर्मेधाः। अतः तत्र सुप्रजाः इति भवति। सुप्रजाः, सुप्रजसौ, सुप्रजसः इति एवं रूपाणि। किन्तु अत्र तु कौसल्या एव कौसल्या सुप्रजाः इति एवं वयं स्वीकर्तुं न शक्नुमः। किमर्थम् इत्युक्ते तदानीं सुप्रजस्य शब्दः अग्रे रेपः अस्ति चेत् सुप्रज ओकारः भवति तत्र। सुप्रजो राम इति भवति तत्र। अतः किन्तु अत्र सकारान्तं कदा भवति? बहुव्रीहिसमासः कृतः चेदेव। कर्मधारयसमासः अथवा तत्पुरुषसमासः कृतः चेत् सकारान्तं न भवति, आकारान्तमेव भवति। अतः कौसल्यायाः अतः शोभना प्रजा इति तत्र तत्पुरुषसमासः एव करणीयः, इत्युक्ते प्रादितत्पुरुषः। उत्तरपदस्य लिङ्गमेव स्वीकरोति। सत्यं, तदानीमेव सुप्रजा इति आकारान्तं भवति। इदानीं कौसल्यायाः सुप्रजा, कौसल्या सुप्रजा, कौसल्या सुप्रजा च असौ रामश्च, कौसल्या सुप्रजा राम, कौसल्या सुप्रजा रामः। तस्य संबोधनं कौसल्या सुप्रजा राम इति। अस्तु महोदय, बहवः धन्यवादाः। अन्ये केऽपि किमपि प्रष्टुमिच्छन्ति वा? नास्ति चेत् अग्रिमश्लोकान् वयम् अग्रिमसप्ताहे पठामः। अस्तु महोदय। अस्तु, राम राम। अस्तु महोदय, शुभरात्रिः। धन्यवादः। शुभरात्रिः। धन्यवादः महोदय। शुभरात्रि। शुभरात्रिः। धन्यवादः महोदय। धन्यवादः, स्वागतं। शुभरात्रिः। शुभरात्रि सर्वेभ्यः। धन्यवादः।